శ్రీవారి చానల్ ప్రేక్షక మహాశయకు స్వాగతం సుబ్రహ్మణ్యేశ్వర స్వామి అష్టోత్తర శతనామావళి ఓం స్కందాయ నమ గుాయ నమ షణ్ముఖాయ నమ य नमः ॐ प्रभवे नमः ॐ पिङ्गलाय नमः ॐ कृत्तिकासूनवे नमः ॐ कृत्तिकासूनवे नमः ॐ शिकिवाहाय नमः ॐ द्विषद्भुजाय नमः ॐ द्विषनेत्राय नमः ॐ शक्तिधाराय नमः ॐ पिशिताशप्रभञ्जनाय नमः ॐ तारकासुरसंहार्ते नमः ॐ रक्षोबलविमर्धनाय नमः ॐ मत्ताय नमः ॐ प्रमत्ताय नमः सैन्यासुरक्षकाय नमः ॐ देवसेनापतये नमः ॐ प्राज्ञाय नमः ॐ कृपालवे नमः ॐ भक् तवत्सलाय नमः ॐ उमासुताय नमः ॐ शक्तिधराय नमः ॐ कुमाराय नमः ॐ क्रौञ्चधारणाय नमः सेनानिये नमः ॐ अग्निजन्मने नमः ॐ विशाखाय नमः ॐ शकरात्मजाय नमः ॐ शिवस्वामिने नमः ॐ गुणस्वामिने नमः ॐ सर्वस्वामिने नमः ॐ सनातनाय नमः ॐ अनन्तशक्तये नमः अक्षोभ्याय नमः ॐ पार्वतीप्रियनन्दनाय नमः ॐ गङ्गासुताय नमः ॐ शरूतये नमः आहुताय नमः ॐ पावकात्मजाय नमः ॐ जृम्भाय नमः ॐ प्रजृम्भाय नमः ॐ उजृम्भाय नमः कमलासनसंस्तुताय नमः ॐ एकवर्णाय नमः ॐ द्विवर्णाय नमः ॐ त्रिवर्णाय नमः ॐ सुमनोहराय नमः चतुर्वर्णाय नमः ॐ पञ्चवर्णाय नमः ॐ प्रजापतये नमः ॐ अहर्पतये नमः ॐ अग्निगर्भाय नमः गर्भाय नमः ॐ विश्वरेतसे नमः ॐ सुरारिग्ने नमः ॐ हरिधर्णाय नमः ॐ शुभकराय नमः वटवे नमः ॐ वटुवेषभृते नमः ॐ पूषाय नमः ॐ गभस्तिये नमः ॐ गहनाय नमः चन्द्रवर्णाय नमः ॐ कलाधराय नमः ॐ मायाधराय नमः ॐ महामायिते नमः ॐ कैवल्याय नमः शङ्करात्मजाय नमः ॐ विश्वयोनये नमः ॐ अमेयात्मये नमः ॐ तेजोनिधये नमः ॐ अनामयाय परमेष्ठिने नमः ॐ परब्रह्माय नमः ॐ वेदगर्भाय नमः ॐ विराजसुताय नमः ॐ पुकन्याभर्ताय नमः ॐ महासारस्वतवृताय नमः ॐ आश्रिताखिलधात्रे नमः ॐ चोरज्ञाय नमः ॐ चोराज्ञाय नमः रोगनाशनाय नमः ॐ अनन्तमूर्तये नमः ॐ आनन्दाय नमः ॐ शिखिण्डिकृतकेतनाय नमः ॐ डम्भा मडम्भाय नमः ॐ महाडम्भाय नमः ॐ वृषाकमये नमः ॐ कारणोपात्तदेहाय नमः ग्रहाय नमः ॐ अणीश्वराय नमः ॐ अमृताय नमः ॐ प्राणाय नमः प्राणायामपरायणाय नमः ॐ वीराद्धहन्त्रे नमः ॐ वीरज्ञाय नमः ॐ रक्तास्याय नमः श्यामकन्दराय नमः ॐ सुब्रह्मण्याय नमः ॐ गुहाय नमः ॐ प्रीताय नमः ॐ ब्रह्मण्याय नमः ब्राह्मणप्रियाय नमः ॐ वेदवेद्याय नमः ॐ अक्षयफलदाय नमः ॐ वल्लीदेवसेनासमेतश्रीसुब्रह्मण्यस्वामिने नमः శ్రీ సుబ్రహ్మణ్యేశ్వర స్వామి అష్టోత్తర శతనామావళి ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేయండి షేర్ చేయండి అలాగే మీ వాల్యుబుల్ కామెంట్స్ ని యూట్యూబ్ కామెంట్ బాక్స్ ద్వారా తప్పకుండా